श्री स्वामिनाथ पञ्चकम् हे स्वामिनाथार्थबन्धो भस्मलिप्ताङ्गगाङ्गेयकारुण्यसिन्धो रुद्राक्षधारिन्नमस्ते रौद्ररोगम् हर त्वम् पुरारेर्गुरोर्मे राकेन्दुवक्त्रम् भवन्तम् माररूपं कुमारं भजे कामपूरं। माम् पाहिरोगाधगोरात् मङ्गलापाङ्गपातेन भङ्गात् स्वराणाम् कालकालस्य सूनम् भजे क्रान्तसानुम् ब्रह्मादये यस्य शिष्या ब्रह्मपुत्रा यस्य सोपानभूतः सैन्यम् सुराश्चापि सर्वे सामवेदादिगेयम् भजे कार्त्तिकेयम् काषाय संवीतगात्रम् कामरोगादिसंहारि भिक्षान्नपात्रम् कारुण्यसम्पूर्णनेत्रम् शक्तिहस्तम् पवित्रम् भजे शम्भुपुत्रम् श्रीस्वामिशैले वसन्तं साधुसङ्गस्य रोगान् सदा संहरन्तम् ओङ्कारतत्त्वं वदन्तं शम्भुकर्णे हसन्तं भजेऽहं शिंशुतम् स्तोत्रं कृतं चित्रचित्रं दीक्षितानन्तरामेण सर्वार्थसिद्ध्यै भक्त्या पठेद्य प्रभाते देवदेवप्रसादात् लवेताष्ठसिद्धिम् इति श्री अनन्तरामदीक्षिताकृत श्रीस्वामिनाथ पञ्चकम्